अधुना आरंभं कुर्मः। अनन्या बाला अस्ति। अनन्या बाला अस्ति। अनन्या तरुणी भविष्यति। अनन्या बाला अस्ति। अनन्या तरुणी भविष्यति। करोति करिष्यति। लिखति लेखिष्यति। अत्र लिखस्यति न भवति, लेखिष्यति। गच्छति गमिष्यति। खादति खादिष्यति। धावति धाविष्यति। क्रीडति क्रीडिष्यति। तस्मिन् बौद्धिकसत्रे भवन्तः गीतं, संस्कृतगीतं भवतु अथवा होली पर्व आगच्छति तर्हि होली पर्वणः विषयम् अधिकृत्य किमपि एकं गीतं प्रस्तोतुं शक्नुवन्ति, अथवा तत्र इतोपि नाम होली पर्वणः गीतम् अभवत्। अनन्तरं स्वागतगीतं प्रस्तोतुं शक्नुवन्ति। संस्थानस्य एका गीतिका भवति। अहम् एकस्मिन् दिवसे तत्र समूहे स्थापितवान् आसम्। संस्थानस्य एकया प्रशिक्षकया गीतम् अस्ति, संस्थानगीतं तत्। तत् श्रुत्वा भवन्तः अभ्यासं कर्तुं शक्नुवन्ति। यदि तावत् नाम सम्यक् भवति चेत् भवद्भ्यः अवसरः भवितुं शक्यते। इतोपि अनुभवकथनमपि अस्ति। तु यदि यस्य सम्यक् भविष्यति, यतोहि अन्याः प्रशिक्षकाः अपि भवन्ति तत्र, तर्हि यः सम्यक् प्रकारेण श्रावयिष्यति वदिष्यति तस्यैव तत्र भविष्यति। ज्ञातवन्तः सर्वेपि? अस्तु, तर्हि गच्छति अभ्यासं कुर्मः वयं। गच्छति गमिष्यति। गमिष्यति। आगच्छति आगमिष्यति। पठति पठिष्यति। लिखति लेखिष्यति। लेखिष्यति। खादति खादिष्यति। पिबति पास्यति। अत्र पिबस्यति न भवति। अत्र पा धातुः न दृश्यधातुः किञ्चित् रूपं भिन्नप्रकारेण चलति न, अतः अत्र भवति पिबति पास्यति। हसति हसिष्यति। क्रीडति क्रीडिष्यति। पश्यति द्रक्ष्यति। पश्यति अत्र दृश्य धातुः अस्ति, अतः तस्य रूपं चलति पश्यति। अतः अत्र भविष्यति द्रक्ष्यति। किं भविष्यति? द्रक्ष्यति। वदति धावति करोति उत्तिष्ठति उत्थास्यति। उपविशति उपवेक्ष्यति। गच्छामि गमिष्यामि। स्वस्य कृते अस्ति चेत् गमिष्यामि। यथा अहं गच्छामि, अहं श्वः गमिष्यामि न। गच्छामि गमिष्यामि। आगच्छामि आगमिष्यामि आगमिष्यति न। पठामि पठिष्यामि। लिखामि खादामि पिबामि पास्यामि। हसामि हसिष्यामि। क्रीडामि
क्रीडिष्यामि पश्यामि द्रक्ष्यामि द्रक्ष्यामि वदामि वदिष्यामि धावामि धाविष्यामि धाविष्यामि करोमि करिष्यामि करिष्यामि उत्तिष्ठामि उत्थास्यामि उत्थास्यामि उपविशामि उपविश्यामि उपवेक्ष्यामि सम्यक् अग्रे एतस्य किञ्चित् अभ्यासं कुर्मः वा न यथा अहं विश्वविद्यालयं गच्छामि अहं श्वः विश्वविद्यालयं गमिष्यामि अहं पुस्तकं पठामि अहं परश्वः पुस्तकम् अथवा रामायणं पठिष्यामि न अग्रिमे यदा भवति तदा भविष्यकालस्य प्रयोगः भवति न तर्हि एकमेकं वाक्यं वदन्तु शालिनी महोदय वदतु मातुलः श्वः गृहम् आगमिष्यामि मातुलः आगमिष्यति अहम् आगमिष्यामि न अन्यस्य कृते अस्ति दूसरे के लिए है तो आगमिष्यति गीता महोदय अहं श्वः रामायणं पठिष्यामि अर्जुन जी अहं पाठे पठिष्यामि अहं पाठं पठिष्यामि सम्यक् प्रीति महोदय अहम् एकं वाक्यं लेखिष्यामि शोभनं विजय दुबे जी अहं दुग्धं पास्यामि अस्तु पिबतु धापू चौधरी अहं जलं पास्यामि अस्तु भवती जलं पास्यति मदन काप्रे महोदय अहं क्रीडां करिष्यति अहम करिष्यति किमर्थम जब मैं बोल रहा हूं कि अहम के साथ पठामि लिखामि गायामि हसामि न तर्हि एवं प्रकारेण एतावत् पर्यन्तं पठितवन्तः वारं वारं तथैव करिष्यन्ति कथं भविष्यति ध्यानेन वदन्तु अहं पठामि अहं लिखामि अत्र लिखति पिबति कुत्र अस्ति दूसरे कोई हैं उनके लिए लिखति अन्यः लिखति अन्यः खादति अन्यः पिबति अन्यः पास्यति लेखिष्यति आगमिष्यति गमिष्यति रमेशः गमिष्यति अहं गमिष्यामि सुरेशः खादति अहं सुरेशः खादिष्यति अहं खादिष्यामि न रमेशः पास्यति अहं पास्यामि रमा हसति रमा हसिष्यति अहं हसिष्यामि शिक्षा जी अहम् एकं चलचित्रं द्रक्ष्यामि विजय दुबे जी अहं कार्यं करोमि अहं कार्यं करिष्यामि पुनः वदतु अहं कार्यं करोमि अहं कार्यं करिष्यामि पूर्वम् उक्तवान् आसीत् अहं कार्यं करोति नाम एतावत् अहं वदामि ध्यानेन शृण्वन्ति चेत् त्रुटिः न भविष्यति न ध्यानेन न शृण्वन्ति इत्याशयः न सम्यक् यत्र पठन्तु अहं वदामि तदेव 1 घंटात्मकः अयं कालः अस्ति 1 घंटा केवल आप निकाल लीजिए 20 दिन सीख जाएंगे इसका फिर धीरे धीरे अभ्यास करते रहिए आवश्यक नहीं है कि आप तुरंत से ही बोलने लगे सरल वाक्य आप जान गए हैं फिर इसका अभ्यास करिए जो त्रुटियां हैं धीरे धीरे दूर होंगी किंतु जब ये ध्यान से पढ़ेंगे तब न ध्यानेन न पठिष्यन्ति चेत् न तो भाषा आगमिष्यति न भाषायां परिष्कारः भविष्यति गीता महोदय महोदय
अहं प्रातः श्वः 6:00 उत्थास्यामि। उत्तमं कार्यं भवत्याः। उपासना महोदय। अहम् अहं प्रप्रस्वा भगवद्गीतां पठिष्यामि। शोभनम्, उत्तमम्। विचिन्त्य वाक्यं वदिष्यन्ति, त्रुटिः न भविष्यति न? चलतु, मानवानां तु अस्ति एव, त्रुटिं कुर्वन्ति एव। करदीपः अस्ति, अनिलकोशः अस्ति, गजः अस्ति, व्याघ्रः अस्ति, अरे कुक्कुरः अस्ति, व्याघ्रः अस्ति। करदीपः, अनिलकोशः, गजः, कुक्कुरः, व्याघ्रः च अस्ति। अत्र व्याकरणस्य नियमानुसारं सन्ति अपि भवितुं शक्नोति, तर्हि अत्र बहुवचनं कुर्मः चेत् तत्र सन्ति भविष्यति न? करदीप, अनिलकोश, गजाः च सन्ति न? एवं कृत्वा नाम बहुवचनं कुर्मः तदा तत्र भविष्यति। एकैकं कुर्मः तदा अत्र, तस्मात् अत्र अस्ति कश्चन एकः व्याकरणस्य नियमः। अस्तु, अत्र च यथा सुरेशः चायं कॉफीं च पिबति, अहं संस्कृतं हिन्दीं अवधीं च वदामि। गीता महोदय, कुतः अस्ति भवती? महोदय क्षम्यता, भवती कुतः अस्ति? अहं गृहे अस्मि महोदय। अरे कुतः, कहाँ से, कस्मात् राज्यात्? अहम् अहमदाबाद नगरतः। अहमदाबाद न, गुजरात। हाँ, तर्हि गीता महोदय गुजरातीं, हिंदीं, संस्कृतम्, आंग्लं च जानाति न? एवं प्रकारेण च सः लड्डुकं रसगोलकं च खादति। ज्ञातवन्तः च इत्यस्य? तर्हि एकमेकं वाक्यं वदन्तु। गीता महोदय वदतु। अहं पाककार्यं वाहनचालनं चित्रकार्यं च जानामि। शोभनम्, उत्तमं। दापूजी। अहम् अभिज्ञानं शाकुन्तलं रघुवंशं कुमारसम्भवं च पठामि। तमं कार्यं भवत्याः। अग्रे शिक्षा जी। अहं कालिदासं भवभूतिम् अपि च जानामि। कालिदासं भवभूतिं च जानामि। अस्तु, सम्यक्, शोभनम्। अग्रे अन्यः। अहं रोटिकं शाकं च खादामि। वाह, शोभनम्, उत्तमं वाक्यम्। इतोपि किं किं खादितुम् इच्छति न? एवं प्रकारेण नाम किं खादितुम् इच्छति, किं वक्तुम् इच्छति, किं पठितुम् इच्छति, किं श्रोतुम् इच्छति, तस्मिन् सन्दर्भे एकम् एकं वाक्यं वक्तुं शक्नुवन्ति। ज्ञातवन्तः सर्वेपि? तर्हि उपासना जी वदेत्। अहं चाय लवणिकं सुपुस्तिकं च खादामि। किम्? अहं चायं लवणिकं सुपुस्तिकं च खादामि। शोभनम्, उत्तमं। शालिनी महोदय। अहं श्वः भगवद्गीतं संक्षेपरामायणं पठिष्यामि। भगवद्गीतां सम्यक्। अग्रे वदिष्यति अर्जुन पंडित।
अहम द्विचक्रकः वायुयानं जलयानं च चलामि चालयामि ना, चालयामि चलाते हैं ना कि चलते हैं? नहीं चलाते हैं तर्हि चालयामि न? यदस्ति तस्मिन् द्वितीया विभक्तिं योजयित्वा न, द्विचक्रिका द्विचक्रिकां, कारयानं वायुयानम्, इतोपि किं, जलयानं च चालयामि न? सम्यक्। आवश्यकं नास्ति यत् सर्वेषाम् अहं नामानि वदामि तदा एव भवन्तः वदन्तु। कुछ तो हैं कि जो अपने आप से हाथ उठाएंगे ही नहीं, नाम बोलेंगे तभी बोलना। हाँ, वदतु विजय जी। अहम रामचरितमानस पाठम श्रीमद्भागवत गीताम शिव महापुराणम च जानामि। ठीक। राधे जी। अर्जुन पंडित महोदय, कृपया म्यूट करो तो। अहम भगवत गीता श्रीमद्भागवत कथां च शृणोमि। भगवत गीतां भगवत कथां च शृणोमि। शोभनम्। चलतु अग्रे चलामः। ऋषि जी, ऋषिराज, भवान् वदतु। हम्म किं किं भवान् खादितुम् इच्छति तद्वदतु। अहं फलं शाकं च खादामि। अथवा किञ्चित् कालपूर्वमेव भवन्तः पठितवन्तः न एतत् भविष्यकाले, अतः एवमपि वक्तुं शक्नोति, अहं फलं शाकं च खादिष्यामि न? सम्यक्, शोभनम्। अग्रे चलामः। अतः शैत्यम् अस्ति अतः स्वेदकं धरति, रुग्णता अस्ति अतः औषधं खादति। नाम किमपि कारणम् अस्ति न, तस्मात् किं करोति तद् वक्तव्यम्। संशयः अस्ति अतः प्रश्नं पृच्छति, परीक्षा अस्ति अतः अध्ययनं करोति, अर्थं न जानाति अतः शब्दकोशं पश्यति, कोरोना अस्ति अतः बहिः न गच्छति। अत्र तु वाक्यं परिवर्तनीयं भविष्यति, कोरोना नास्ति अतः बहिः गच्छति न? अस्तु, तर्हि इदानीं किमपि कारणं न, विश्वविद्यालयः उद्घटितः अस्ति अतः विश्वविद्यालयं गमिष्यामि, पठितुम् इच्छा अस्ति अतः पठिष्यामि न? अथवा पठति। हाँ, शिक्षा जी। ग्रीष्मकालः अस्ति अतः श्वेतवस्त्रं धारयामि। ग्रीष्मकालः अस्ति अतः श्वेतवस्त्रं धारयामि। सम्यक्। धापू चौधरी। धनम् अस्ति अतः अहं दानं करोमि। अस्तु, करोतु दानम्, अहं स्वीकरिष्यामि। गीता जी। महोदय, अत्र मम समीपे कोलाहलः बहु अस्ति। अस्तु, प्रीति महोदय। अहम संस्कृत न जानामि अतः अध्ययनं करोमि। अहं संस्कृतं न जानामि अतः, अथवा संस्कृतभाषां जानामि। किमर्थम्? अहं संस्कृतभाषां वक्तुं न शक्नोमि, एवं वदति। जानाति तु एवं तु अस्ति न, जानाति, किन्तु केवलम् अहं सम्भाषणं न जानामि अतः अध्ययनं करोमि। सम्यक्। सम्भाषणं न जानामि अतः अध्ययनं करोमि। राधे।
राधे राधे। समयः नास्ति अतः अहं क्रीडाङ्गणे न गच्छामि। अहं चिन्तितवान् यथा वक्तारः वदन्ति न, समयः नास्ति अतः अहम् अधिकं न वदामि अथवा अधिकं न वदिष्यामि। अस्तु गीता महोदय। पिपासा अस्ति अतः अहं जलं पिबामि। हाँ सम्यक, पिपासा अस्ति अतः जलं पिबामि। उपासना जी। बुभुक्षा अस्ति अतः अहं भोजनं करोमि। बुभुक्षा अस्ति अतः भोजनं करोमि। अग्रे चलामः। सर्वेपि ज्ञातवन्तः। ऋषिराज। आं महोदय। रोटिकाम् अस्ति अतः अहं रोटिकां खादिष्यामि। रोटिका अस्ति न, अस्ति भवति इत्यस्थाने प्रातिपदिक शब्द है, मूल शब्द होता है, केवल उसमें विभक्ति नहीं लगती अस्ति अथवा भवति के साथ जब साक्षात है तो। अतः रोटिका अस्ति अतः रोटिकां खादिष्यामि। आं महोदय। अत्र पश्यन्तु, धनम अस्ति अतः दानं करोति अथवा दानं करोमि, साहाय्यं करोमि, क्रीडामि न, वस्तूनि क्रीणामि। भवन्तः इतोपि किं किं कर्तुं शक्नुवन्ति, किं करिष्यन्ति न, तत् यदि वक्तुम् इच्छन्ति चेत् वदन्तु। गीता महोदय। धनम् अस्ति अतः अहं भवतः कृते गुरुदक्षिणां ददामि। धन्यवादः, उत्तमं वक्तुं। हाँ उपासना जी। धनम् अस्ति अतः अहं साहाय्यं करोमि। साहाय्यं तु अभवत्, तत्र दानम् अभवत्, साहाय्यं क्रीणामि अथवा किमपि कस्मिन् सन्दर्भे साहाय्यं कर्तुं शक्नोति। नाम मम कथनस्य आशयः एवं भवति, भवन्तः नवीनं वाक्यं वदन्तु न, चेत् भाषाभ्यासः भविष्यति, या त्रुटिः अस्ति सापि दूरी भविष्यति न। अस्तु सम्यक्, शोभनं। प्रीति महोदय। धनम वदनात् परं भवन्तः हस्तम् अधा कुर्वन्तु न, अन्यथा अहं बारं आह्वयिष्यामि। वदतु महोदय। धनम अस्ति अतः संगणकं क्रीणामि, अत्र अस्ति क्रीणामि। धनम अस्ति अतः संगणकं क्रीडामि। सम्यक्। क्रीडामि। ज्वरः अस्ति, कश्चन अस्ति ज्वरेण पीडितः, तर्हि ज्वरः अस्ति अतः किं किं करिष्यति। ज्वरः अस्ति अतः औषधं ददाति न, ज्वरः अस्ति अतः उष्णजलं पिबति, ज्वरः अस्ति अतः किं किं करिष्यति। ऋषिराज। ज्वरः अस्ति अतः औषधं ददाति। चलतु, सम्यक् भवतु, चिन्ता मास्तु। हाँ धापू चौधरी। मम समीपे धनं न अस्ति अतः अहं वित्तकोशं गच्छामि। वित्तकोशं गच्छाति। सम्यक्। गीता महोदय। आं महोदय। ज्वरः अस्ति अतः अहम् आर्द्ररसं पिबामि। सम्यक्। शालिनी महोदय। ज्वरः अस्ति अहं कषायं पिबामि। अतः तु विस्मृतवती, मूलं यदस्ति ज्वरः अस्ति अतः कषायं पिबामि। ज्वरः अस्ति अतः विश्रामं करोमि अथवा विश्रामं करोति न। ज्वरः अस्ति अतः शीतवस्त्रं मस्तके स्थापयति न। ज्वरः अस्ति अतः किं किं कुर्वन्ति, एवमेव नाम वाक्याभ्यासः अपि भवति, किञ्चित् चिन्तनमपि भवति न। उपासना जी। ज्वर अस्ति अतः अहं विद्यालयं न गच्छामि। विद्यालयं न गच्छामि। शोभनं, सम्यक्। एकं कारणं प्राप्तम्। विजय जी।
संस्कृतं भाषां जानामि अतः अन्यं सहायतां करोमि। अस्तु, सम्यक्, शोभनम्। अत्र पश्यन्तु, वाक्यानि दत्तानि सन्ति, भवन्तः अभ्यासं कर्तुं शक्नुवन्ति न। कारणं वृष्टिः भवति, अतः छत्रं धरति, अतः छत्रं धरति न। प्रदूषणम् अस्ति, अतः श्वासरोगः भवति। परीक्षा समीपे अस्ति, अतः अध्ययनं करोति। वस्त्रं मलिनम् अस्ति, अतः क्षालयति न। बुभुक्षा अस्ति, अतः फलं खादति। एवमेव भविष्यति। भवन्तः इदानीं विवाहकालः भवति न, विवाहः अस्ति, अतः मित्रम् आह्वानं करोति न। दूरवाणीं कृत्वा आगच्छति, आगच्छतु एतस्मिन् दिवसे मम विवाहः अथवा मम भ्रातुः विवाहः, एवं यत्किमपि अस्ति न, सम्बन्धिनः विवाहः, आगच्छतु। सिंहः, किं सिंहः नदीतीरे वसति? न, सिंहः नदीतीरं न वसति। किं सिंहः तीरे न वसति। गृहे वसति? न, सिंहः गृहे न वसति। किं सिंहः वाटिकायां वसति? न, सिंहः वाटिकायां न वसति। सिंहः वाटिकां न वसति। किं सिंहः वने वसति? सम्यक्। सिंहः वने एव वसति न। एव, एव इत्यस्य प्रयोगः निश्चित रूपेण। अब किसी के घर में तो नहीं रहेगा ना तो वाटिका में रहता है, ना तो नदी के तीर में, वो तो भटकता रहता है एकम। लेकिन मुख्यम गृहम तस्य किमस्ति? वनम न। अतः सिंहः वने एव वसति। सार्वजनिकस्थले तु आगत्य न अत्र भविष्यति न, अथवा तत्र गृहं गन्तुम् इच्छन्ति चेत् बहवः तत्र सन्ति, नाम तादृशं वातावरणं यत्र सिंहानां वासः, व्याघ्राणां वासः भवति, तदा तत्र जनाः द्रष्टुं गच्छन्ति। किन्तु तत् गृहं नास्ति, न तु नदीतीरम् अस्ति, न तु वाटिका अस्ति न। विशिष्टं स्थानं प्रायशः वनम् एव उच्यते। तादृशं वातावरणं तत्र भवति। पश्यामः, यथा मीनः जले एव निवसति। मीनः स्थले निवसति? जले एव वसति। पक्षी नीडे एव वसति न। सिंहः वने एव वसति। एवं प्रकारेण भवन्तः एकम् एकं वाक्यं वक्तुं शक्नुवन्ति। तर्हि प्रीति महोदय, क्या होता है गुरु? किं? नीडः, नीडः घोषला। आंग्ले वदति भवति नेस्ट न। NEST, नेस्ट। नेस्ट मीन्स घोषला। आमोद। तर्हि संस्कृते भवति शब्दः नीडः। शिक्षा जैन जी। शिक्षिका संस्कृतम् एव वदति। सम्यक्, शोभनम्। ऋषिराजः। विष्णु वैकुण्ठे एव वसति। वैकुण्ठे एव वसति। शोभनम्। शालिनी महोदय। बालकः अन्नम् एव खादति। बालः अन्नमेव खादति। सम्यक्। उपासना जी। वानर, वानर पेड़ को क्या बोलेंगे? वृक्षः। वृक्ष।
वानरः वृक्षा एव तत्र तु भविष्यति वृक्षे वानरः वृक्षे एव निवसति अथवा वसति। अस्तु अस्तु प्रायशः तु वानराणाम् अन्यत्रापि भवति। भवतु वाक्यमस्ति। वानरः वृक्षे एव निवसति। विजयदीप सर्पः बिलम् एव निवसति। सर्पः विले एव निवसति। सम्यक्। अधुना निश्चयार्थम् एकम् अत्र वयं पश्यामः। एतादृशं वाक्यमस्ति यथा बालः प्रातः आसन्दे उपविश्य दुग्धं पिबति एव। न बालः प्रातः आसन्दे उपविश्य दुग्धं पिबति एव नाम पिबति एव। निश्चयः अस्ति यत् निश्चयेन पिबति। दुग्धं पिबति उपविश्य अयं विषयः मुख्यरूपेण नास्ति, मुख्यः नास्ति। मुख्यः विषयः अस्ति पिबति एव, निश्चयेन पिबति। अग्रे अस्ति बालः प्रातः आसन्दे उपविश्य दुग्धम् एव पिबति नाम पिबति, किन्तु अत्र उक्तम् अस्ति यत् निश्चयरूपेण दुग्धमेव पिबति, न तु जलं पिबति, न रसं पिबति, न अन्यं किमपि पिबति, न केवलं दुग्धमेव पिबति। अग्रिमं वाक्यमस्ति बालः प्रातः आसन्दे उपविश्य एव, न उत्थाय न पिबति, उपविश्य एव सम्यक् प्रकारेण उपविशति तदा एव पिबति दुग्धम्। अग्रे पुनः अस्ति नाम अत्र कथं निश्चयार्थः अस्ति, किन्तु सर्वत्र कथं प्रयोगं कर्तुं शक्नुमः तस्य एकम् एव अत्र उदाहरणमस्ति। तदेव बालः प्रातः आसन्दे एव उपविश्य दुग्धं पिबति नाम बालः किं करोति, आसन्दे एव उपविश्य। आसन्दः अस्ति अन्यत्र न उपविशति कुत्रापि, पर्यङ्के शय्यायाम् अथवा कटे, न आसन्दे एव। आसन्दे एव निश्चयरूपेण आसन्दे एव उपविश्य दुग्धं पिबति। पुनः अस्ति बालः प्रातः एव, तन्न सः मध्याह्ने पिबति, न रात्रौ पिबति, न सायं पिबति, न कदा, प्रातः एव, प्रातः काले एव पिबति। पुनः बालः एव, न युवकः, न वृद्धाः, युवती, महिलाः इत्यादयः न पिबन्ति। कः पिबति, बालः एव। ज्ञातवन्तः सर्वेपि। नाम सर्वत्र अस्य अव्ययस्य कथं प्रयोगः भवति तदेव उदाहरणरूपेण आसीत्। अग्रे चलामः। यदि औषधं स्वीकरिष्यति तर्हि स्वस्थः भविष्यति। अर्जुन महोदय, अहं जानामि भवान् मन्दिरे अस्ति, म्यूट् भवतु। प्रवासं यदि प्रवासं करिष्यति तर्हि अनुभवं प्राप्स्यति। यदि अभ्यासं करोति तर्हि ज्ञानं प्राप्स्यति, अथवा यदि अभ्यासः अस्ति तर्हि ज्ञानं प्राप्स्यति अथवा भविष्यति। नाम यदि अस्ति अथवा भवति एतयोः द्वयोः प्रयोगः भवति तदा प्रातिपदिकरूपेण प्रथमा विभक्तेयोः प्रयोगः करणीयः। न यथा अभ्यासः अस्ति अथवा अभ्यासः भवति, किन्तु यदि अन्यं किमपि क्रियापदं योजयामः यथा अभ्यासं, यदि अभ्यासं करोति, यदि अभ्यासं, अत्र तु यदि प्रवासं करोति, अस्ति इति योजयितुम् इच्छति तदा यदि प्रवासः भवति तर्हि अनुभवं प्राप्स्यति। ज्ञातवन्तः मम कथनस्य आशयः? नाम हिंदी में किंचित बोधयामि। जब आप अस्ति और भवति का प्रयोग करेंगे तो प्रथमा विभक्ति में ही प्रयोग होगा। यथा अभ्यासः अस्ति, प्रवासः अस्ति, अथवा प्रवासः भवति, अभ्यासः भवति, ज्वरः भवति, ज्वरः अस्ति, ईंधनम् अस्ति, धनम् अस्ति। किंतु यदि इसके अतिरिक्त अगर आप करते हैं प्रयोग तो वहां पर इसको द्विवचन में कर्म में कर देंगे ना, अतः द्विवचन में इसका प्रयोग होगा।
तर्हि यदि अभ्यासं करोति तर्हि ज्ञानं प्राप्स्यति न, यदि प्रवासं करोति तर्हि अनुभवं प्राप्स्यति। एवमेव एकमेकं वाक्यं वदन्तु। अवगतवन्तः वा न? वाक्यम् अवगतवन्तः सर्वेपि? आं महोदय। अथवा इतोपि उदाहरणानि वदामि? ज्ञातवन्तः महोदय। अस्तु, तर्हि वदतु गीता महोदय, भवती एव वदतु। आं महोदय। यदि धनम् अस्ति तर्हि अहं विदेशं गमिष्यामि। उत्तमं कार्यं। गच्छतु, एकवारं भ्रमणं करणीयं न? आं महोदय। शालिनी महोदय। यदि पुस्तकम् अस्ति तर्हि अहं ददामि। शोभनं कार्यं भवत्याः तु। पुस्तकम् अस्ति तर्हि दास्यति न? जनाः पुस्तकं न ददति। ऋषिराजः अथवा शिक्षाजी वदतु पूर्वं। यदि अहं वस्त्रं प्रक्षालयामि तर्हि अहं धारयामि। विजेतु। यदि ज्वरः अस्ति अतः अहम् औषधं ददाति। अहं ददामि, अहं ददाति नहीं, ददामि। आं महोदय। अग्रे मदन काप्रे महोदय। यदि कार्य समाप्त अस्ति तर्हि भवान् गच्छतु। हाँ, यदि कार्यं समाप्तं न, अथवा यदि कार्य समाप्तिः अभवत् तर्हि गच्छतु, तर्हि भवान् गच्छतु। सम्यक्। चाहिए क्या सर? किम? यदि कार्य समाप्तम तर्हि हाँ, कार्यम है ना, कार्यम है, अतः समाप्तम उसके साथ लगेगा। यदि कार्यम समाप्तम अथवा तर्हि कार्य समाप्ति ही कर दीजिए। कार्य, यदि कार्य समाप्ति ही अथवा कार्यस्य समाप्ति ही अभवत्, कार्य की समाप्ति हो गई ना, यदि कार्यस्य समाप्ति ही अभवत् तर्हि गृहं गच्छतु। तो प्रीति महोदय। प्रवेश का न, मम पार्श्वे तु प्रवेश इत्यस्य नास्ति। तत्र पाठ्यक्रमः किं, ते तु पुस्तकं प्रेषयन्ति न? सर पुस्तक नहीं है मेरे पास। इस आप प्रवेश संस्कृत भारती के द्वारा जो चलती है उसके लिए पूछ रही है ना? अभी दिया है ना आपके यहाँ। अच्छा, मेरे इसके लिए तो समूह में आपको पीडीएफ भेजी जाती है ना, वही है जो पीडीएफ प्रतिदिन मिलता है। कल जो पढ़ाया गया था उसको नहीं मिला है तो आज वो भेज दिया जाएगा। ठीक है सर। नहीं, सिर्फ थोड़ा सा आना चाहिए इसलिए करती हूँ मैं। प्रीति महोदय। यदि धनम अस्ति तर्हि रसगोलकं खादामि। धनमस्ति तर्हि रसगोलकं खादतु। सम्यक्। अहमपि खादितुम् इच्छामि। न, एकाकी न खादतु, यदा गच्छति तदा मामपि सूचयतु। धापू चौधरी। यदि उत्तमं पुस्तकम् अस्ति तर्हि अहं सम्यक् रूपेण पठामि। सम्यक्। नाम भवती उक्तवती तदा एका कथा मम स्मरणे आगता। एकवारम् एकः युवकः नाम एकस्य गुरोः शिष्यः रेलयाने यात्रां करोति स्म। तदा तस्य यः नाम अथवा गुरोः स्थाने तत्र कुर्मः याज्ञिकः न, नाम यः यजमान् न, एकस्य पंडितस्य यजमान् यात्रां करोति स्म तु रेलयाने। तर्हि बुभुक्षितः आसीत् सः, यः यजमानः आसीत् यः, सः स्वस्य भोजनं निष्कास्य खादितुम् आरब्धवान्। तदा नाम
यः पंडितः आसीत् सः पृष्टवान् किं यजमान एकाकी एव खादति? तर्हि सः उक्तवान् न पंडित जी, साकेन खादामि। ज्ञातवन्तः? सः पृष्टवान् यजमान पूरिकाम् एकाकी एव खादति? तर्हि यः आसीत् यजमानः सः उक्तवान् न पंडित जी, पूरी शाकेन खादामि। तस्य कथनस्य आशयः आसीत् यत् एकाकी एव खादति, मम विषये न पृच्छति, मुझको नहीं पूछा, क्या क्यों यजमान अकेले ही खा रहे हैं? तो कहे नहीं पंडित जी, पूरी अकेले ही खा रहे हैं? तो कहे नहीं पंडित जी, सब्जी के साथ खा रहे हैं। हाँ अस्तु, अत्र तु हास्यम् आसीत्। चलतु अग्रे चलामः। यदि तर्हि, इतोपि किञ्चित् वाक्यं वदन्तु, तर्हि अग्रे चलिष्यामः तदा न। विजय दुबे जी एकं वाक्यं वदतु। विजय दुबे, उपासना जी। अब जब कोई बोल रहा हो तब बीच में महोदय, यदि कार्यं समाप्तम् अभवत् आं महोदय, वदतु। यदि स्वास्थ्य सम्यक् अस्ति तर्हि अहं कार्यालयं गच्छामि। यदि स्वास्थ्यं, न स्वास्थ्यम्। अग्रे प्रीति महोदय। यदि ग्रीष्मोऽस्ति तर्हि व्यजनं चालयामि। अस्तु विजय जी वदतु। यदि कार्यं समाप्तम् अभवत् तर्हि भोजनं करोति। तर्हि भोजनं करोति, खटक रहा है ना, भोजनं करोमि, अथवा तत् पूर्णं वाक्यं वदतु। तर्हि सः भोजनं करोति न। गीता महोदय। कक्षायाम् अवकाशः अस्ति, अतः अहं संस्कृत पुस्तकं प्रदर्शनीं द्रष्टुं गमिष्यामि। सम्यक्। शिक्षा नायक। यदि वृद्धः अस्ति तर्हि अहं साहाय्यं करोमि। प्रीति महोदय भवती वाक्यम् उक्तवती। यदि बुभुक्षा अस्ति तर्हि भोजनं पचामि। ऋषिराजः। आं महोदय, यदि प्रदर्शनी उत्तमा अस्ति तर्हि ते पश्यन्ति। सम्यक्, शोभनम्। अग्रे चलामः। यत् सुभाष चंद्र बोसः उक्तवान् यत्, उक्तवान् इति पठितवन्तः न? उक्तवान्, उक्तवती न? पुरुषः अस्ति चेत् उक्तवान्, पठितवान्, गतवान्, खादितवान्, लिखितवान्, पीतवान् न? वती तथैव स्त्रीलिङ्गे वती, पीतवती, उक्तवती, गतवती, खादितवती, आगतवती। अत्र कि न यथा भवति आंग्ले दैट, हिंद्यां की न। सुभाष चंद्र ने कहा था कि, तर्हि सुभाष चंद्र बोसः उक्तवान् यत् त्वं मह्यं रुधिरं यच्छ अहं तुभ्यं स्वतन्त्रतां दास्यामि। भवन्तः हिन्द्यामपि यत् कथनमस्ति तत् वक्तुं शक्नुवन्ति। श्रीलाल बहादुर शास्त्री महोदयः उक्तवान् यत् जय जवान जय किसान, अथवा माता उक्तवती यत् सम्यक् प्रकारेण पठतु। पिता उक्तवान् यत् विद्यालयस्य शुल्कम् अनन्तरं दास्यामि। एवमेव किमपि यः
किम् उक्तवान् तद् वक्तुं शक्नुवन्ति। हा ऋषिराजा वदतु। आं महोदय। रामः उक्तवान् यत् जननी जन्मभूमि भूमिस्र सौग्रादपि गरीयसी। जननी जन्मभूमिश्च स्वर्गादपि गरीयसी। सम्यक। राधे राधे जी। खून खून को संस्कृत में क्या कहते हैं? रुधिर, रुधिरम न त्वं मह्यम रुधिरम यच्छ अहम तुभ्यं स्वतंत्रतां दास्यामि न। आं महोदय। यः यत् किमपि हाँ वदतु। गुरुजी, हाँ ये तुम मुझे खून दो मैं तुम्हें आजादी दूंगा, तो ये हिंदी में नहीं बोल सकते तो बात चल रही। कोसा उक्तवान यत् तुम मुझे खून दो मैं तुम्हें तो आजादी हिंदी में ही बोल दीजिए। अब हो गया ना। अब आपको जो हिंदी में कहा तो ना, आपको जो याद हो आप बोल दीजिए, कोई दिक्कत नहीं। दूंगी। धन्यवाद। आवश्यकं नास्ति, किंतु संस्कृतम वयं अब अंग्रेजी वाले जो पढ़ेंगे तो वो हिंदी में थोड़ी बताएंगे। अगर कोई हिंदी में भी भाषण दिया तो वो इंग्लिश में ही बताएंगे ना। जी जी। इफ यू विल गिव मी द ब्लड, आई विल गिव यू फ्रीडम, ऐसे जो कुछ होगा एवं प्रकारेण भविष्यति। गीता महोदय। गोपाल मिश्र महोदयः उक्तवान् यत् सर्वे कक्षायां समयेन आगच्छन्तु। समय विषये सर्वेषाम् अवधानं स्यात्। प्रायशः सर्वेपि विलम्बेन आगच्छन्ति। अहं सज्जता निमित्तं 10 निमेषपूर्वं प्रायशः अहं सङ्गणकं तु प्रायशः इतोपि पूर्वं यदा कदा नाम अन्तर्जालीय समस्या भवति तस्मात् विलम्बः भवितुं शक्नोति, अन्यथा तु प्रायः समयेन भवति। यदि विलम्बेन कस्मात् यथाद्य आसीत् अहं सूचनां दत्तवान् तर्हि किञ्चित् विलम्बेन कक्षा समाप्ता अपि भविष्यति, न 5 निमेष इतोपि। तर्हि विलम्बेन आरम्भं करोमि चेत् विलम्बेन भवति अपि, किन्तु भवन्तः समयेन नागच्छन्ति। तथा च ये सर्वे अन्येपि ये सन्ति कक्षायां तेपि नागच्छन्ति, कथं भविष्यति अत्र न। पञ्जीकरणं कृतवन्तः, अन्येषां तु स्थानं भवन्तः स्वीकृतवन्तः, तस्मात् यतोहि 50 छात्राणामेव पञ्जीकरणं जातम् आसीत् तत्र, तर्हि आगच्छन्ति अपि न। तर्हि भवन्तः नागच्छन्ति, भवताम् अपेक्षया अन्यः कोऽपि आगन्तुं शक्नोति स्म, यस्य इच्छा अस्ति। तर्हि एवं कुर्वन्तु यत् सर्वे प्रतिदिनं प्रायशः यदि कस्मादपि कारणात् भवति चेत् सूचयन्तु। किन्तु 1 होरा तु मन्ये प्रातः काले तु एतावत् नाम किमपि कार्यं न भवति महत्वपूर्णं, यत् कक्षां कोऽपि वदेत् यत् कक्षां न करोतु। सायंकाले तु व्यस्तता भवति। शिक्षा नायक जी। चाणक्यः उक्तवान् न हि सर्वं सर्वे जानाति यत् कः वदिष्यति। आम् आम् अहं श्रीमान्। चाणक्यः उक्तवान् यत् न हि सर्वं सर्वे जानाति। न हि सर्वः सर्वं जानाति, सर्वज्ञो नास्ति कश्चन न। सम्यक् शोभनम्। आम् महोदय। उपासना जी। मुद्राराक्षसस्य वाक्यम्। आम् जानामि। आं महोदय। व्यासः उक्तवान् यत् परोपकारः पुण्याय पापे परिपूर्णम्। कुत्रापि गन्तुम् इच्छा अस्ति वा? भवती बहु शीघ्रं वदति। आं महोदय। व्यासः उक्तवान् यत् परोपकारः पुण्याय पापे परपीडनम्। पापाय परपीडनम्। अहं किमर्थं वदामि, गन्तुम् इच्छा अस्ति नाम शीघ्रं वदन्ति चेत् त्रुटिः भवति। शनैः शनैः वदन्तु, एक एक शब्द दे करके, एक एक वर्णों को देख करके बोलेंगे तो त्रुटि नहीं हो। व्यासः उक्तवान् यत् परोपकारः पुण्याय पापाय परपीडनम्। किमस्ति अस्माकं तत्र बुद्धौ एवम् अस्ति यत् यत् अवगच्छामः
यत् सरलम अस्ति तत् शीघ्रम वदामः ना, जो समझ रहे हैं उसको तो जल्दी से बोल दीजिए, जहां कठिनाई हुई वहां धीरे धीरे अटक जाते हैं। तो इस प्रकार से बोलें कि दूसरे को लगे ही नहीं कि हमको नहीं आ रहा है, जो आ रहा है वहां भी धीरे से पढ़ेंगे, तो जहां नहीं आ रहा है वहां पढ़ेंगे धीरे धीरे, तो कोई पकड़ ही नहीं पाएगा। और दो दो वर्णों में, तीन वर्णों में तोड़ करके बस विराम न करिए ना। परोपकार है तो बीच में विराम न, परोपकार, परोपकार अथवा परोपकार, हाँ, चाहे दो वर्णों पहले करिए, पहले तीन वर्ण करिए, या फिर चार वर्ण, इस प्रकार से करके तोड़ेंगे। कर्मण्येवाधिकारस्ते मा फलेषु कदाचन, त्रुटि है ना, जननी जन्मभूमिश्च स्वर्गादपि गरीयसी ना। सर्वेभ्यः अस्ति, मम कृतेपि अन्येभ्यः अपि। प्रायशः तु अहं तस्मात् शीघ्रं न, यत् जानामि तस्मिन् शीघ्रं वदामि, किन्तु गतिः समाना एव भवति ना, जिससे किसी को पता न चले कि आपको नहीं आ रहा है ना। धीरे धीरे पढ़ेंगे तो जहां गलती है उसको सही करते हुए चलेंगे। अग्रे कोऽपि किमपि वाक्यं वक्तुं शक्नोति इच्छति अथवा अग्रे चलामि? यथा, यथा तथा, यथा तेन्दुलकरः क्रीडति तथा अहं न क्रीडामि, यथा पीटी उषा धावति तथा राकेशः न धावति न, अथवा राकेशः। यथा रजकः वस्त्रं क्षालयति तथा सुरेशः वस्त्रं न क्षालयति, अथवा तथा अहं न क्षालयामि। यथा पत्रकारः वार्तां लिखति तथा अहं न लिखामि। यथा माता भोजनं पाचयति तथा अहं न पचामि। यथा गुरुः पाठयति अथवा शिक्षकः पाठयति तथा अहं न पाठयामि। ज्ञातवन्तः सर्वेपि? अथवा इतोपि वाक्यं वदामि। यथा यथा वाल्मीकिः काव्यं रचितवान् आदिकाव्यं तथा अन्यः न रचितवान्। यथा वेदव्यासः महाभारतं लिखितवान् तथा बृहत् काव्यम् अन्यः कोऽपि न लिखितवान्। यथा तथा, यथा राजा तथा प्रजा, यथा नाम तथा गुणः। हाँ, वदतु कः वक्तुमिच्छति? गीता महोदय। आं महोदय, यथा गोपाल मिश्र महोदय संस्कृतं वदति तथा अहं न वदामि। सम्यक्, अभ्यासं करिष्यति चेत् वदिष्यति नाम। महोदय धन्यवादः। शिक्षा जी। यथा कालिदासः काव्यं रचितवान् तथा कोऽपि न रचितवान्। सम्यक्। उपासना जी। ऋषिराजः। वदतु वदतु। आम् महोदय, यथा अनुजा घटनां स्मरति तथा अहं न स्मरति। तथा अहम न स्मरामि। बहुत मार खाओगे गलती किए तो। हाँ, ध्यान से इसका मतलब नहीं पढ़ रहे हो ना, कहीं और मन लग रहा है। सम्यक् प्रकारेण पठतु। चलतु, अन्यस्य कस्यापि कोऽपि प्रश्नः तु नास्ति? यत् अवशिष्टमस्ति किञ्चित् श्वः पठिष्यामः न। अद्यतनकक्षा अत्रैव विरामः भविष्यति। शान्तिमन्त्रम् उक्त्वा विरमामः। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखमाप्नुयात्। ॐ शान्तिः शान्तिः शान्तिः। धन्यवादः। पुनर्मिलामः। नमो नमः। धन्यवादः। राधे राधे। धन्यवादः महोदय, पुनर्मिलामः।